लक्ष्मी विलास नरसिंह गुणाकरेश वैकुंठ केशव जनार्दन चक्रपाणे भक्तार्तिनाशन हरे मधुकैटभारे भूयात् बदर्यधिपते तव सुप्रभातम्। लक्ष्मीः प्रसन्नवदना जगदाद्यशक्तिः कृत्वाङ्गरागललितं सुमनोज्ञवेषा संस्तौति शब्दमधुरैर्मुरमर्दनं त्वा भूयात् बदर्यधिपते तव सुप्रभातम्। ब्रह्मा महेश गुरुकाव्य सरस्वती च सम्प्राप्य तुङ्गहिमशृङ्गमये प्रदेशे संसेवयन्ति पदाम्बुजयुग्मकं ते भूयात् बदर्यधिपते तव सुप्रभातम्। इन्द्रादयः सुरगणांश विमानदिव्यैः प्राप्ताः कराञ्जलिपुटा भवदन्तिकैः उद्घोषयन्ति सततं जगदेकनाथं भूयात् बदर्यधिपते तव सुप्रभातम्। सूर्यादयो ग्रहगणा नभस्स्थले च दस्रादितारकगणैः सहिता सुनम्राः मन्दारचम्पककरा बहुपुष्पयुक्ताः द्रष्टुं बदर्यधिपते तव सुप्रभातम्। देवर्षि नारद सनन्दन योगिवर्याः सप्तर्षयो भृगुमरीचि वसिष्ठमुक्ताः द्वारे पठन्ति शुभवेद सुरम्यगाथा भूयात् बदर्यधिपते तव सुप्रभातम्। रम्भादयोऽप्सरगणाः सह नृत्यगीतैः गन्धर्वतुम्बुरुमुखाः सह वाद्यघोषैः गायन्ति गीतसरसैरिह कीर्तिपुञ्जम् भूयात् बदर्यधिपते तव सुप्रभातम्। श्रीशङ्करार्यमुनिमध्वमहायतीन्द्राः रामानुजार्य प्रभुवल्लभदेशिकेन्द्राः गाथा विरच्य निगमागमतत्त्वसाराः नित्यं जगुस्तव यशो विमलं प्रभातम्। भास्वानुदेति विगता हिमशीतबाधा स्नात्वा च वह्निसलिले खलु यात्रिणो हि नीत्वोपचारनिचयाः प्रभुदर्शनार्थम् तिष्ठन्ति चत्वरमुखे तव सुप्रभातम्। हेमेषु राजतमयेषु घटेषु नीत्वा शीतोष्णतोयदधिदुग्धघृतादिकं च स्नानोन्मुखाद्विजवराः सह वेदपाठैः भूयात् बदर्यधिपते तव सुप्रभातम्।